श्री स्वामी समर्थ. भगवान विष्णूंचे हे श्री व्यंकटेश स्तोत्र. व्यंकटेशो वासुदेवाः प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविन्दो गोपति कृष्णकेशो गरुध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधर पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्रकार पुरातनः रमानाथो महाभर्ता मधुरः पुरुषोत्तमः चोलपुत्र प्रियशान्तो महादिनावरप्रदः श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवास श्रियपतिः अच्युतानन्तगोविन्दो विष्णुवेङ्कटनायकः सर्वदेवकशरणं सर्वदेवकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इति दकीर्ति यस्य विष्णुरमिततेजसः त्रिकालयः पठे नित्य पाप तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भय नास्ति कदाचनः कपुत्रो लभते पुत्रान् निर्धतो धनवान् भवते रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यदधिष्ठतं लोके तत् प्राप्तोत्य संशयः ऐश्वर्यराजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णुलोकैकसोपानं सर्वदुःखैकनाशनं सर्व ऐश्वर्यप्रदं नृणा सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणादुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः. श्रीकृष्णार्पणमस्तु.